नमः। हरिः ओम्। अस्या जरासो दमा मरित्राः अर्चद्धूमासो अग्नजः पावकाः श्विती च यश्वात्रासो भुरण्यवः वनर्षदो वायवो न सोमाः यजानो मित्रा वरुणा यजा देवागोऋतं बृहत् अग्ने यक्षिस्वन्दमम् अश्विना पिबत गोसुतं दीद्यग्निशुचिव्रता ऋतुना यज्ञवाहसा द्वे विरूपे चरतस्वर्थे अन्यान्या वत्समुपधापयेते हरिरन्यस्यां भवति स्वधावान् शुक्रो अन्यस्यां ददृशे सुवर्चाः पूर्वा परञ्चरतो माययितौ शिशु क्रीडन्तौ परियातो अध्वरम् विश्वान्यो भुवनाभिचष्टे ऋतो नन्यो विदधज्जायते पुनः त्रीणि शतात्रिसहस्राण्यग्निम् त्रिगोंशच्च देवानवचा सपर्यन् औक्षन् घृतैरास्तृणन् बर्हिरस्मै आदिद्धोतारण्यशादयन्त अग्निनाग्निः समिध्यते कविर्गृहपतिर्युवा हव्यवाज्जुह्वास्यः अग्निर्देवानाञ्जठरम् पूतदक्षः कविक्रतुः देवो देवेभिरागमत् अग्निश्रियो मरुतो विश्वकृष्टयः आत्वेषमुग्रमव ईमहे वयम् ते स्वानिनो रुद्रिया वर्षनिरोणिजः सिगोहान हे शक्रतवः सुदानवः यदुत्तमे मरुतो मध्यमे वा यद्वा वमे सुभगासो दिविष्ठ ततो नो रुद्रा उत वान्वस्य अग्ने वित्ताद्धविषो यद्यजामः ईडे अग्निग्स्वसन्नमोभिः इह प्रसप्तो विचयत्कृतन्नः रथैरिव प्रभरे वाजयद्भिः प्रदक्षिणिन्मरुतागस्तोममृध्याम् श्रुतिश्रुत्कर्णवन्निभिः देवैरग्ने सयावभिः आसीदन्तु बर्हिषि मित्रो वरुणो अर्यमा प्रातर्यावाणो अध्वरम् विश्वेषामदितिर्यज्ञियानाम् विश्वेषामतिथिर्मानुषाणाम् अग्निर्देवानामव आवृणानः सुमृडीको भवतु विश्ववेदाः त्वे अग्ने सुमतिं भिक्षमाणाः दिवि श्रवो दधिरे यज्ञियासः नक्ता च चक्रुरुषसा विरूपे कृष्णं च वर्णमरुणं च सन्धुः त्वामग्न आदित्यास आस्यम् त्वाञ्जिह्वागोषु च यश्चक्रिरे कवे त्वागोरातिशाचो अध्वरेषु सश्चिरे त्वे देवा हविरदन्त्याहुतं नित्वा यज्ञस्य साधनम् अग्ने होतारमृत्विजम् मनुष्वद्देव धीमहि प्रचेतसम् जीरन्दूतममर्त्यम् तिष्ठा हरिरथ आयुज्यमानायाहि वायुर्न नियुतो नो अच्छाम् पिबास्यन्धो अभिसृष्टो अस्मे इन्द्रस्वाहाररिमा ते मदाय कस्य वृषासु ते सचा नियुत्वान् वृषभोरणत् वृत्रः सोमपीतये इन्द्रम् वयम् महाधने इन्द्रमर्भे हवामहे युजम् वृत्रेषु वज्रिणम् द्वितायो वृत्रहन्तमः विद इन्द्रः शतक्रतुः उपनो हरिभिः स्तुतम् ससूर आजनयन् ज्योतिरिन्द्रम् अयाधिया तरणिरद्रिबर्हाः ऋतेन शश्मी नवमानो अर्कैः व्यसृधो अस्रो अद्रिर्बिभेद उतत्यदाश्वस्वियम् यदिन्द्रनाहुषीष्वा अग्रे विक्षु प्रतीदयत् भरेष्विन्द्रगो सुहवगो हवामहे
అగోహో ముచగో సుకృతం దైవ్యంజనం అగ్నిం మిత్రం వరుణగో సాతయే భగం ద్యావా పృథివీ మరుత స్వస్తయే మహిక్షేత్రం పురుశ్చంద్రం వివిద్వాన్ ఆదిత్సఖిభ్యశ్చరథగో సమైరత్ ఇంద్రో నృభిరజనద్దీద్యానః సాకం సూర్యముషసంగాతుమగ్నిం పురుణో లోకమనునేషి విద్వాన్ సువర్భజ్యోతిరభయజ్ఞ స్వస్తి రిష్వాత ఇంద్రస్థవిరస్య బాహు ఉపస్థేయామ శరణా బృహంతా ఆనో విశ్వాభిరోతిభిः సజోషాః బ్రహ్మజుషాణో హర్యశ్వయాహి వరీవృజత్స్థవిరేభిः సుషిప్ర అస్మే దధద్వృషణగో సుష్మమింద్ర ఇంద్రాయ గావ ఆశిరం దుదుహ్రే వజ్రణే మధు యత్సేముపహ్వరే విదత్ హరి ఓం.